शिरसा देवम् गौरीपुत्रं विनायकं, भक्तावासं स्मरे नित्यम् आयुः गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमञ्च षष्ठं विकटमेव च सप्तमं विघ्नराजञ्च धूम्रवर्णं दधाष्टमम् नवमं बालचन्द्रञ्च त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या धराधिलभते षट्टिर्मासै फलम् लभे संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पये गणेशस्तोत्र प्रणम्यसिरसा देवम् गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुः गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमञ्च षष्ठं विकटमेव च सप्तमं विघ्नराजञ्च धूम्रवर्णं दधाष्टमम् नवमं बालचन्द्रञ्च नायकम् एकादशं गणपतिं द्वादशं तु गजानरम् द्वादशहितानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्न भयम् लभते विद्या धनाधि लभते धनम् शिरसा देवम् गौरीपुत्रं विनायकम् भक्तावासं स्मरिनित्यम् आयुक्ता गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं षष्ठं विकटमेव च सप्तमं विघ्नराजञ्च धूम्रवर्णं तथाष्टमम् नवमं बालचन्द्रञ्च हितारिनामाली त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्या सर्वसिद्धिकरं प्रभो विद्याधिलभते विद्या लभते विद्या, धनम् प्रणम्यसिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयु म्बोदरं पञ्चमञ्च षष्ठं विकटमेव च सप्तमं विघ्नराजञ्च धूम्रवर्णं तधाष्टमम् नवमं बालचन्द्रञ्च दशमं तु विनायकम् मानि त्रिसन्ध्यं यः नरः न च विघ्नभयं तस्या सर्वसिद्धिकरं प्रभो विद्याथी लभते विद्या लभते धनम् ¡Putra! पुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुक्मात्रसिद्धये प्रथमं वक्रतुण्डञ्च एकदन्तं द्वितीयकम् तृतीयं कृष्णपिङ्गाक्षम् गजवक्त्रं। चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजञ्च ओम्रवर्णं तथाष्टमम् नवमं बालचन्द्रञ्च दशमं तु विना द्वादशैतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्या लभते धनम् पुत्रार्थ पुत्र मोक्षार्थी लभते जपेत् गणपति स्तोत्रम् षट् संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पये स्तोत्र सम्पूर्णम् प्रणम्यसिरसा देवम् गौरी मं बालचन्द्रञ्च दशमं तु विनायकम् एकादशं गणपतिम् द्वादशं तु गजाननम् द्वादशैतारिनामानि त्रिसन्ध्यं यः पठेन्नरः न च तस्या सर्वसिद्धिकरं प्रभो विद्यार्थी विद्या धन पुत्रार्थी लभते पुत्रा, पुत्रा। मोक्षार्थी लभते गतिम् गणपतिस्तोत्रम् षट् निर्वासै फलं लभे संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा समर्पयेत् Are you? सप्तमं विघ्नराजञ्च धूम्रवर्णं तथाष्टमम् नवमं बालचन्द्रञ्च दशमम् सहितानि नामानि त्रिसन्ध्यम् यः